अस्यां ईपीजी पाठशालायां भवतां स्वागतम्। अद्य पाठस्य विषयो वर्तते रीतिदोषयोः उद्गम विकासौ काव्यशास्त्र प्रस्थानानि च। अत्र भवन्तः ज्ञास्यन्ति यत् कथं रीतेः दोषस्य च काव्यशास्त्रे उद्गमः विकासश्च जातः। पञ्च पाठ्यांशतत्त्वानि सन्ति। रीतेः उद्गमः, रीतेः विकासः, दोषस्य उद्गमः, दोषस्य विकासः, काव्यशास्त्रस्य प्रस्थानानि। तानि प्रस्थानानि भवन्ति रसप्रस्थानम्, अलङ्कारप्रस्थानम्, रीतिप्रस्थानम्, ध्वनिप्रस्थानम्, वक्रोक्तिप्रस्थानम्, औचित्यप्रस्थानम् च। एष एव विषयः अस्य पाठस्य विराजते। इदानीं काव्यशास्त्रे रीतिशब्दः यस्मिन् अर्थे प्रयुज्यते तदर्थे अन्येपि बहवः शब्दाः प्रयुज्यन्ते। तत्र रीतिशब्दः तु वर्तत एव। प्रवृत्तिशब्दः, वृत्तिशब्दः, संघटनाशब्दः, मार्गशब्दः, एते शब्दाः प्रायेण समानार्थरूपेण काव्यशास्त्रे प्रयुज्यन्ते। तत्र रीतिशब्दं वयं विचारयामः। रीतिशब्दः रीङ् प्रस्रवणे इति धातोः रीङ् गतौ इति धातोश्च क्तिन् प्रत्यये कृते निष्पद्यते। एवं रीतिशब्दे द्वयोः धात्वोः अर्थः संगतः विराजते। गतिरूपः, प्रस्रवणरूपः, प्रवाहरूपः अर्थः रीतिशब्दस्य पदार्थे अन्वितो भवति। काव्यशास्त्रीय रीतिशब्दस्य उद्गमः वेदः स्वीकर्तुं शक्यते। तत्र वेदे मन्त्रः अस्ति, मन्त्रः विराजते महीवरीतिः शवसा सरत् पृथक्। अत्र प्रयुक्तः रीतिशब्दः प्रस्रवणार्थात् रीङ् धातोः निष्पन्नः विराजते। तस्य धारा अर्थः अत्र वर्तते। एवं अस्य मन्त्रस्य अर्थः भवति धारा विभज्य अधो सरति। यथा धारा, जलधारा अधो विभज्य सरति गच्छति, धारा अधः गच्छति। कथं गच्छति? यथा गावः विभज्य स्वस्वदेवगृहं प्रविशन्ति। एवं वाते वाजुर्या नद्येव रीतिः। अत्र गत्यर्थात् रीङ् धातोः व्युत्पादितो रीतिशब्दो मार्गे गमने च प्रयुक्तः विराजते। तामस्य रीतिः पशोरिव। अत्र प्रयुक्तस्य रीतिशब्दस्य सायणानुसारेण स्वभावः, गतिश्च अर्थः विराजते। रीतिशब्दस्य एते अर्थाः विस्तरेण भवता आचार्य जयमन्त मिश्र प्रणीतायां काव्यमीमांसायां द्रष्टुं शक्यन्ते। अस्तु, इदानीं वयं विचारयामः काव्यशास्त्रे प्रयुज्यमानस्य रीतिशब्दस्य एवं वेदप्रयुक्तरीतिशब्दस्य स्वभाव मार्गादि अर्थेन सम्बन्धः
वक्तुं शक्यते। काव्यशास्त्रे हि रीत्यर्थे प्रवृत्तिमार्गाद्यः शब्दाः प्रयुक्ता एव विराजन्ते। भारतेन नाट्यशास्त्रे प्रयुक्तः यः वर्तते प्रवृत्तिशब्दः। असौ प्रवृत्तिशब्दः एव रीतेः मूलत्वेन स्वीकर्तुं शक्यते। पृथिव्यां नानादेश वेश भाषाचारवार्ताः ख्यापयति इति प्रवृत्तिः सा कथ्यते या अस्यां पृथिव्यां नानादेशैः वेशैः भाषाभिः आचारैश्च सम्बद्धाः प्रवृत्तिः ख्यापयति। प्रवृत्तिशब्दस्य एवं सम्बन्धः देशेन वेशेन व्यवहारेण भाषया च कथितः। यथा प्रवृत्तिशब्दस्य सम्बन्धो देशेन भाषया च प्रतिपादितः, तथा अग्रेपि रीतिपदस्य सम्बन्धः आलङ्कारिकैः विदर्भादि देशेन स्वीकृतः। एवं भरतस्य प्रवृत्तिशब्दः यः विराजते स प्रवृत्तिशब्दः वेशाचारादीनामपि कुक्षौ स्थापनेन व्यापकः वर्तते। रीतिशब्दस्तु देशभाषाभ्यामेव सम्बन्धेन व्याप्यः विराजते। एवं रीतेः उद्गमस्य स्थलं वेदः नाट्यशास्त्रं च इति वक्तुं शक्यते। रीतेः विकासः कथं जातः इत्यपि समासेन ज्ञातव्यं भवति। वस्तुतः रीतेः विकासः भरतात् प्रारभते इति तु पूर्वं मया प्रतिपादितं। तस्य रीतिशब्दस्य सम्बन्धः देशेन वर्तते। भरतेन रीतेः प्रवृत्तेः सम्बन्धः वा देशेन प्रतिपादितः। तेन आवन्ती, दाक्षिणात्या, पाञ्चाली, औड्रमागधी रूपाः चतस्रः प्रवृत्तयः उक्ताः। नाट्यशास्त्रस्य अयं श्लोकः चतुर्विधा प्रवृत्तिश्च प्रोक्ता नाट्यप्रयोगतः आवन्ती, दाक्षिणात्या च पाञ्चाली चौड्र मागधी। तत्र हर्षचरिते एकं पद्यं लभ्यते। तत्पद्यम् इदं भवन्तः पश्यन्तु। श्लेषप्रायमुदिच्येषु गौडे स्वक्षरडम्बरम् उत्प्रेक्षा दाक्षिणात्येषु कृत्स्नमेकत्र दुर्लभम्। भामहेन रीतीनां सम्बन्धः अस्मकादिभिः देशैः सूचितः, प्रतिपादितः, किन्तु निराकृतः। यतो हि देश सम्बन्धेन रीतीनाम् आनन्त्यं भवेत्। रीतीनां विवेचनं देशसम्बन्धेन समीचीनं नास्ति। किन्तु तथापि भामहेन विदर्भादि देशेन एव सम्बद्धं रीतीनां नाम स्वीकृतम्। वामनः प्रतिपादयति विशिष्टपदरचना रीतिः विशेषो गुणात्मा। पदरचनायां विशेषः वैशिष्ट्यं समागच्छति गुणैः। ये 24 गुणाः प्रतिपादिताः, तैः गुणैः पदरचनायां वैशिष्ट्यम् आगच्छति। अतः गुणविशिष्ट पदरचनाया वर्तते सा रीतिः इति रीतेः लक्षणं कृतं। तेन प्रायोवादमाश्रित्य वैदर्भी, गौडी, पाञ्चाली रूपाः तिस्रः रीतयः देशविशेषेण सम्बन्धस्य निषेधेऽपि देशनाम्नैव स्वीकृताः वामनेन। अग्रे कुन्तकः रीतिशब्दस्य स्थाने मार्गशब्दं प्रयुङ्क्ते। सुकुमारमार्गः, विचित्रमार्गः, मध्यममार्गश्च। कविस्वभावाधारेण कश्चन कविः सुकुमारस्वभावः भवति। असौ समासहीनां
कवितां प्रणयति। एवं कश्चित् कविः विचित्रस्वभावः भवति, असौ दीर्घसमासां रचनां तनोति विदधाति। एवं कश्चन कवि भवति यत्र सुकुमारस्वभावस्य विचित्रस्वभावस्य च तत्र मिश्रणं भवति, सामञ्जस्यं भवति। कविस्वभावाधारेण कुन्तकेन त्रयः मार्गाः स्वीकृताः। उद्भटेन रीतिशब्दः न प्रयुज्यते, अपितु वृत्तिशब्दः प्रयुज्यते। असौ वदति यत् उपनागरिका परुषा कोमलाख्याः तिस्रः वृत्तयः भवन्ति। उद्भटस्यैव मतं मम्मटेनापि अनुसृतं, काव्यप्रकाशे तेन वृत्तिशब्देनैव उपनागरिकादयः वृत्तयः स्वीकृताः। एताः वृत्तयः उपनागरिकाद्याः याः सन्ति ता वृत्तयः वैदर्भी प्रभृति शब्दैः अभिधीयन्ते। एवं तत्र काव्यप्रकाशे सूचितं विराजते। रुद्रटेन समासम् आश्रित्य चतस्रः रीतयः प्रतिपादिताः। तत्र समासस्य सर्वथा अभावे वैदर्भी द्वयोस्त्रयाणां वा पदानां समासे पाञ्चाली, पञ्चानां सप्तानां वा पदानां समासे मध्यसमासा लाटी, यथा संभवं दीर्घसमासा गौडी चेति चतस्रः रीतयः समासरूपवृत्त्याश्रयेण स्वीकृताः। तत्र रुद्रटस्य एताः पङ्क्तयः द्रष्टुं शक्यन्ते। वृत्तेरसमासाया वैदर्भीरीतिरेकैव वृत्तेः समासवत्यास्तत्रस्यो रीतयस्तिस्रः पाञ्चाली लाटीया गौडीया चेति नामतो भीता लघुमध्यायत विरचन समासभेदादिमास्तत्र द्वित्रिपदा पाञ्चाली लाटीया पञ्चसप्तवा यावत् शब्दाः समासवन्तो भवति यथाशक्ति गौडीया। अग्निपुराणे अपि चतुर्विधानामेव रीतीनां चर्चा विलोक्यते। वाग्विद्या सम्प्रतिज्ञाने रीतिः सापि चतुर्विधा इत्यादि वचनेन वैदर्भ्यादयश्चतस्रः एव रीतयः सन्ति। ध्वनिसिद्धान्तस्य प्रवर्तकः आनन्दवर्धनः रीतिशब्दं न प्रयुङ्क्ते, संघटना शब्दं प्रयुङ्क्ते। तन्मतेन संघटना द्विधा भवति। एका असमासा संघटना, दीर्घसमासा संघटना द्वितीया, एवं मध्यसमासा संघटना तृतीया। ध्वन्यालोकस्य तृतीये उद्योते संघटनायाः गुणानां च सम्बन्धः विस्तरेण विवेचितः। संघटनायाः नियामकत्वेन तत्र वक्तृवाच्यादयः निरूपिताः सन्ति। रीतिप्राधान्यवादिनः ये वामनादयः सन्ति ते आनन्दवर्धनेन ध्वन्यालोके कटाक्षिताः सन्ति। तेषाम् उपरि तेन कटाक्षः कृतः वर्तते यत् ते स्थूलग्राहिणः भवन्ति वामनादयः। तत्र एकः श्लोकः वर्तते, असौ श्लोकः भवता द्रष्टव्यः। अस्फुटस्फुरितं काव्य तत्त्वमेतद् यथोदितम् अशक्नुवद्भिः व्याकर्तुं रीतयः सम्प्रवर्तिताः। ध्वनिनामकं यत् काव्यतत्त्वं वर्तते तत् प्रकटयितुम् असमर्थाः ये ब्राह्मणादयः तैः रीतयः सम्प्रवर्तिताः सन्ति। एवं रीतिशब्दस्यापि तत्र प्रयोगः ध्वन्यालोके लभ्यते, किन्तु संघटना शब्दं प्रयुङ्क्ते सिद्धान्तरूपेण आनन्दवर्धनः ध्वन्यालोके। राजशेखरः कथयति वचनविन्यासक्रमो रीतिः। शब्दानां विन्यासस्य यः क्रमः, या परिपाटी विराजते सा परिपाटी एव रीतिः कथ्यते। तत्र काव्यात्मकदृष्ट्या रीतेः प्रादुर्भावः कथं जातः इति राजशेखरेण काव्यात्मकदृष्ट्या
विहितम्। वैदर्भी गौडी पाञ्चाली रूपायाः तस्याः रीतेः उद्भवः परिणीतायाः साहित्यविद्या बद्ध्वा वसंवदात् काव्यपुरुषात् काव्यमीमांसायां प्रतिपादितः। काव्यपुरुषः यः अस्ति तस्य विवाहः साहित्यविद्यया साकं जातः। ततः साहित्यविद्यायाः बद्ध्वा वसंवदी भूय यः काव्यपुरुषः वर्तते स काव्यपुरुषः रीतीनाम् उद्भवं चकार। तत्रत्या रीतेः उद्भवस्य या घटना विराजते सा एवं काव्यमीमांसायां राजशेखर प्रणीतायां लिखितं वर्तते। तथा विधा कल्पयापि तया अवसंवदीकृतः समासवद् अनुप्रासवद् योगवृत्ति परंपरा गर्भं जगाद सा गौडीया रीतिः। तथा विधा कल्पयापि या यदीषद वसंवदीकृतः ईषद समासाम् ईषदनुप्रासम् उपचार गर्भं जगाद सा पाञ्चाली रीतिः। यतत्यर्थं च स तया वसंवदीकृतः स्थानानुप्रासवत् असमासं योगवृत्तिगर्भं च जगाद सा वैदर्भी रीतिः। एवं तिसृणां रीतीनां काव्यपुरुषादुद्भवः राजशेखरेण सूचितः। वैदर्भ्याः महत्त्वं स प्रतिपादयति कि यदा साहित्यविद्या बद्ध्वा अत्यन्तवसंवदीभूतः काव्यपुरुषः तदा समास रहितां स्थानानुप्रास युक्तां रीतिं प्रादुरभावयत्। असौ वैदर्भ्याः प्रशंसां करोति, कथयति वाग्देवता वसति यत्र रसप्रसूतिः लीलापदं भगवतो मदनस्य यच्च प्रेङ्खद्विदग्धवनिताञ्चितराजमार्गं तत्कुण्डिनं नगरमेष विभुर्बिभर्ति। तत्रैव विदर्भदेशात् सम्बद्धा विदर्भदेशे एव वैदर्भ्याः रीतेः प्रादुर्भावः समभूत्। अतः वैदर्भी इति नाम जातम्। आचार्यः ध्वनिविरोधी अनुमानवादी महिमभट्टः वैदर्भी रीतेः प्रशंसां करोति। विनोत्कर्षापकर्षाभ्यां स्वदन्तेऽर्था न जातुचित् तदर्थमेव कवयो लङ्कारान् पर्युपासते। भोजेनापि रिङ्गतौ इति धातोः सा व्युत्पत्त्या रीतिरुच्यते इति गत्यर्थकात् रिङ् धातोः रीतिशब्दस्य व्युत्पत्तिः प्रतिपादिता। रूयकेनालङ्कार सर्वस्वे गुणाः संघटनापदवाच्यायाः रीतेः एव धर्माः प्रतिपादिताः। नरेन्द्रप्रभसूरिना वृत्त्यनुप्रासनिरूपणप्रसङ्गे 12 रीतयः प्रतिपादिताः सन्ति। कवर्गस्य आवृत्त्या कार्नाटी रीतिः भवति। चवर्गस्य आवृत्त्या कौन्तली रीतिः भवति। तवर्गस्य आवृत्त्या कोङ्कणी रीतिः भवति। पवर्गस्य आवृत्त्या बनवासिका रीतिः भवति। अन्तस्थवर्णावृत्त्या त्रावणी रीतिः भवति। ऊष्मणां वर्णानाम् आवृत्त्या माधुरी रीतिः भवति। द्वयोस्त्रयाणां वर्गाणां वा आवृत्त्या मात्सी रीतिः भवति। एकवर्गस्थ वर्णद्वयावृत्त्या मागधी रीतिः भवति। स्वान्त संयोगी वर्गवर्णावृत्त्या ताम्रलिप्तिका भवति। एवं उण्ड्री पौण्ड्री इत्यादयः 12 रीतयः तत्र नरेन्द्रप्रभसूरिना प्रतिपादिताः। एतत् सर्वं जयमन्तमिश्रप्रणीतायां काव्यात्ममीमांसायां भवद्भिः द्रष्टुं शक्यन्ते। शारदातनयेन प्रसिद्धासु चतस्री रीतिषु सौराष्ट्री द्राविडी चापि रीत्यो योजिते। तत्र शारदातनयेन 5,000,000 रीतीनां सूचना प्रदत्ता। एवं प्रकारेण रीतीनां क्रमिकः विकासः जायमानः आसीत्। किन्तु वचन पुरुषभेदेन यदि रीतयः प्रतिपाद्यन्ते तर्हि
एवं भवति अनन्त्यं भवति रीतीनाम्। अतः चतस्रः एव रीतयः स्वीकार्याः एवं परामर्शः दत्तः यत् चतस्रः रीतयः एव स्वीकरणीयाः भवन्ति। तत्र भावप्रकाशने उक्तं शारदातनयेन तत्र वैदर्भ पाञ्चाल लाट गौड विभागतः सौराष्ट्री दावडी चेति रीतिद्वयमुदाहृतं प्रतिवचनं प्रतिपुरुषं तदवान्तरजातितः प्रतिप्रीति आनन्त्यात् संक्षेप्य प्रोक्ताः कविभिः चतुर्विधेत्येषा। तासु पंचोत्तरशतं विधाः प्रोक्ताः मनीषिभिः। एवं विश्वनाथेनापि रीतिः विचारिता, पंडितराज जगन्नाथेनापि प्रसंगतः रीतिः चर्चिता। एवं रीतेः बहुधा विकासः जातः। रीतेः स्वरूपं यदि विचार्यते तर्हि स्वरूप निरूपकाणि वाक्यानि सन्ति। गुणविशिष्टपदरचना रीतिः इति वामनस्य वाक्यं वर्तते। वचनविन्यासक्रमो रीतिः इति राजशेखरः कथयति। रसस्योपकारिका पदसंघटना रीतिः इति विश्वनाथः कथयति। पदविन्यासभङ्गी रीतिः इति सिंहभूपालः प्रतिपादयति। एवं सर्वासु रीतेः परिभाषासु इदमेव आगच्छति यत् रीतीनाम् आधारः भाषा वर्तते। भाषायां पदानि प्रयुज्यन्ते, पदानां प्रयोगः कथं कर्तव्यः, समासवन्ति वाक्यानि भवन्तु, दीर्घसमासवन्ति कठोरवर्णानि वाक्यानि भवन्तु इति संक्षेपेण इदमेव वक्तुं शक्यते यत् रीतीनां सम्बन्धः भाषाभिः विराजते। एषा रीतिः वामनेन काव्यस्य आत्मा स्वीकृता। अस्य वामनमतस्य अनुगमनम् अमृतानन्दयोगिनापि कृतम्। असोऽपि काव्यात्मानं रीतिमेव मनुते, किन्तु अन्येषां मते रीतिः काव्यस्य आत्मा नास्ति, अपितु पदसंघटनारूपा वर्तते। अतः अवयवसंस्थानस्य शरीरे अवयवसंघटनायाः यत् स्थानं वर्तते तदेव स्थानं वर्तते काव्ये रीतेः इति। रीतेः काव्यात्मता निरस्ता पश्चात् सर्वैः शरीराश्रिततया। एवं अत्र समासेन रीतेः उद्गमः विकासश्च प्रदर्शितः। अग्रिमः बिन्दुः वर्तते, पाठ्यांशत्वं वर्तते, दोषस्य उद्गमः। काव्ये दोषाणामपि निरूपणं भवति। दोषाः काव्ये हेयाः भवन्ति, त्याज्याः भवन्ति। यदा दोषाणां स्वरूपं न ज्ञायते तदा ते के दोषाः सन्ति, के त्याज्याः सन्ति इति ज्ञातुं न शक्यते। अतः काव्यशास्त्रस्य दोषस्वरूपनिरूपणमपि विराजते विषयः। काव्ये दोषः सर्वथा परिवर्जनीयः भवति। तत्र भामः कथयति एकमपि पदं सदोषं काव्ये न प्रयोज्यम्। काव्ये यदि एकमपि पदं सदोषं भवति तर्हि कविता देवी तथैव निन्दिता भवति यथा कुपुत्रेण काचन माता। माता कुपुत्रेण यथा निन्दिता भवति तथैव एकेन सदोषेण पदेन कविता निन्दिता भवति, कविः अपि निन्दितः भवति। अतः सर्वथा प्रयत्नः कर्तव्यः यत् दोषः क्वचिदपि न आगच्छेत्, दोषस्य अभावः काव्ये भवेत्। भामहेन उक्तं सर्वथा पदमप्येकं न निगाद्य मवद्यवत् विलक्ष्मणा हि काव्येन दुःसुतेनेव निन्द्यते। न कवित्वमधर्माय व्याधये दण्डनाय वा कुकवित्वं पुनः साक्षान् मृतिमाहुर्मनीषिणः। विद्वांसः कथयन्ति अकवित्वं वरं कुकवित्वात्। कुकवित्वं साक्षात् कवेः मरणमेव वर्तते। यतो हि यः यशः शरीरेण जीवति
असो एव जीवति यदि कुकवित्वम् आगच्छति तेन कस्यचित् पुरुषस्य अयशः प्रवर्धते अतः अयशः न भवेत् तादृशं काव्यं प्रणेतव्यं यस्मिन् काव्ये दोषः एकोऽपि न भवेत् एवं दोषाणाम् अभावोपरि तस्य भामहस्य मतं विराजते। अग्रे दण्डी अपि दोषाणां परिहार्यता अनिवार्यरूपेण स्वीकृता। एकः अपि यदि दोषः भवति तदा सम्पूर्णमेव काव्यं यत् भवति तत् सौन्दर्यहीनं संजायते। यथा काञ्चन काया कामिनी विराजते तस्याः कपोले यदि कुष्ठरोगः भवति, कुष्ठस्य स्वित्रस्य चिह्नं भवति तर्हि सर्वं सौन्दर्यं तस्य समाप्तं भवति। तथैव एकेनैव दोषेण समग्रं काव्यं दूषितं भवति इति दण्डिः कथयति। दण्डिनः इमौ श्लोकौ द्रष्टव्यौ भवतः। गौर्गौः कामदुघालोके सुप्रयुक्ता स्मृता बुधैः दुष्प्रयुक्ता पुनः गोत्वं प्रयुक्तुः सैव संसति तदल्पमपि नोपेक्षं काव्यं दुष्टं कथंचन स्याद् वपुः सुन्दरमपि स्वित्रेणैकेन दुर्भगं। स्वित्रं कुष्ठरोगः उच्यते। एवं दोषाणां परिहार्यता प्रतिपादिता वर्तते दण्डिना। तर्हि दोषाभावस्य अनिवार्यता या अत्र प्रतिपादिता वर्तते अलङ्कारशास्त्रेषु तस्याः मूलं यत् विराजते वेदः वर्तते। वेदः अपि दुष्टां वाणीं प्रयोक्तुं निषेधति। असौ वदति यत् आख्यानम् एकं प्रसिद्धं वर्तते यथेन्द्र शत्रुः स्वरतोपराधात्। दुष्टः शब्दः स्वरतो वर्णतो वा मिथ्या प्रयुक्तो नतमर्थमाह स वाग्वज्रो यजमानं हिनस्ति यथेन्द्र शत्रुः स्वरतोपराधात्। इंद्रशत्रुः इति शब्दः अस्ति। तत्र त्वष्ट्रा एकः आसीत्, स अभिचारयागं करोति। त्वष्ट्रा इंद्रशत्रुः विवर्धस्व इति मंत्रः ऊहितः। तत्र इंद्रशत्रु शब्दे इकारः उदात्तः कर्तव्यः, किन्तु इकारः अनुदात्तः कृतः। इंद्रशत्रु शब्दस्य अन्त्यः यः वर्णः वर्तते उकारः समासान्तु स एव उदात्तः कृतः। तेन इंद्रशत्रु शब्दस्य अर्थान्तरं जातम्। एतत् कथानकं प्रसिद्धं वर्तते कि यथा इंद्रशत्रु शब्दस्य प्रयोगेन कथं त्वष्टा पराजितः अभूत्, तस्य पुत्रः वृत्रः अभूत् और वृत्रः इंद्रेणैव हतः। यतो हि स्वरेण दूषितस्य इंद्रशत्रु शब्दस्य प्रयोगेण तत्र अर्थः विवक्षितः अर्थः न प्रत्यायितः। इंद्रः एव शत्रुः भवति, आहन्ता निहन्ता यस्य तादृशः मम पुत्रो भवेत् इत्यर्थः जातः। अतः वृत्रासुरेण हतः इति कथा तु प्रसिद्धा वर्तते। एवं दोषस्य एष प्रभावः भवति। एवं दोषस्य उद्गमः यः वर्तते स वेदात् व्याकरणाच्चेति वक्तुं शक्यते। इदानीम् अग्रिमः बिन्दुः अस्ति दोषस्य विकासः। भरतस्य नाट्यशास्त्रे 10 काव्यदोषाः प्रतिपादिताः सन्ति। गूढार्थम्, अर्थान्तरम्, अर्थहीनं, भिन्नार्थम्, एकार्थम्, अभिप्लुतार्थम्, न्यायादपेतं, विषयं, विसन्धि, शब्दच्युतं वै 10 काव्यदोषाः। तदनन्तरं भामहेन नेयार्थ क्लिष्ट अन्यार्थ अवाचक अयुक्तिमत गूढ़ शब्दाभिधान नामकाः 6 अर्थदोषाः। एवं श्रुतिकट्वादयः 4 पददोषाः इति 10 दोषाः प्रतिपादिताः। सन्निवेश विशेषेण तेषां क्वचित् अदोषत्वमपि प्रतिपादितं। दण्डिनापि एवं 10 एव दोषाः प्रतिपादिताः, किन्तु नाम्नि कश्चन भेदः भवति। अपार्थं, व्यर्थमेकार्थं, संशयमपक्रमं,
शब्दहीनं यतिभ्रष्टं भिन्नवृत्तं विसन्धिकं देशकालकलालोकन्यायागमविरोधी च इति दोषाः दशैवेति वर्ज्याः काव्येषु सूरिभिः। वामनेन कथितं गुणविपर्ययात्मनो दोषाः। गुणानां विपर्ययः भवति, गुणविपरीताः गुणाभावरूपाः एव दोषाः एवं अभावस्वरूपत्वं गुणानां तेन स्वीकृतम्। तत्र दोषाः अपि नैके निरूपिताः काव्यालङ्कार सूत्रे। एवं दोषाङ्कुश शब्देन इदमपि निरूपितं यत् कः दोषः कुत्र गुणः भवति, दोषाभावरूपः वा भवति इति तत्र विराजते। एवं अग्रेपि वर्धमानः दोषाः वर्तते क्रमः दोषाणां। तत्र अन्ते दोषाः काव्यशास्त्रे यदि संक्षेपेण वक्तुं शक्यन्ते तत् दोषाः पञ्चधा स्वीकर्तुं शक्यन्ते सामान्यतः। तत्र दोषाः पददोषाः, ये पदे एकस्मिन् पदे भवन्ति। तदनन्तरं पदांशदोषाः, ये पदस्य प्रकृतिभागे प्रत्ययभागे भवन्ति। तदनन्तरं वर्तते वाक्यदोषाः, वाक्यमात्रगताः वाक्यगाः दोषाः। तो एवं तृतीयः वाक्यगतः दोषः, अर्थगतः दोषः चतुर्थः, रसगतः दोषस्तु पंचमः। एवं पदगतः, पदांशगतः, वाक्यगतः, अर्थगतः, रसगतश्चेति दोषाः सामान्येन पंच प्रकाराः एव अत्र स्वीकर्तुं शक्यन्ते। येषाम् अवान्तरभेदाः बहवः सन्ति, ते काव्यप्रकाशादौ अन्यत्र ये ग्रन्थाः सन्ति काव्यशास्त्रस्य तत्र ते द्रष्टुं शक्यते। दोषस्य स्वरूपविषये वामनेन तु गुणविपर्ययः दोषः इति प्रोक्तं। पश्चात्तनैः दोषस्य लक्षणं कृतं रसापकर्षकाः दोषाः। रसस्य प्रतीतौ ये विघ्नम् उत्पादयन्ति, रसं ये विघ्नन्ति, ते दोषशब्देन कथिताः। मुख्यार्थहतिः दोषः इति मम्मटेन प्रतिपादितं। तत्र रसश्च मुख्यः इति उक्तं। मुख्यः वस्तुतः रस एव काव्ये वर्तते। एवं अपकर्षहेतवः ये सन्ति ते एव दोषशब्देन अत्र गणिताः सन्ति। वस्तुतः समेषां दोषाणां मूलं यत् वर्तते तत् मूलं वर्तते अनौचित्यम्। अतएव ध्वन्यालोके वर्तते अनौचित्यादृते नान्यद् रसभङ्गस्य कारणम्। अनौचित्यं किम् उचितं वर्तते किम् अनुचितं वर्तते, अस्य विवेकः कविना कर्तव्यः। तत्र औचित्यस्य अनौचित्यस्य च आधाराः भवन्ति। किम् आश्रित्य औचित्यस्य अनौचित्यस्य च निर्णयः कर्तव्यः, तर्हि तत्र वर्तते लोकः शास्त्रं च। लोकाधारेण शास्त्राधारेण च इदम् उचितम् इदम् अनुचितम् इति च विचार्यते। यदि लोक विरुद्धं किंचित् काव्ये प्रयुज्यते उच्यते, शास्त्र विरुद्धं प्रयुज्यते, तदेव दोषः आगच्छति, अनौचित्यम् आगच्छति। तर्हि काव्यस्य यः पाठकः भवति स रसप्रतीतिकरणे विघ्नम् अनुभवति। कविं प्रति अश्रद्धा तस्य जायते, येन काव्यपठने असौ न प्रवर्तते। अतः दोषस्य सर्वथा अभावः काव्ये भवेत् इति भामहादीनां मतं वर्तते। किन्तु अग्रे केचन आचार्याः सन्ति, ते आचार्याः उक्तवन्तः यत् नहीं, निर्दुष्टं काव्यं सदोषं काव्यं दुष्टं काव्यम् इत्यादयः व्यवहाराः भवन्ति। अतः सदोषेऽपि शब्दार्थे काव्यत्व व्यवहारः सम्भवति। कीटाणुविद्धरत्नादि साधारण्येन काव्यता दुष्टेष्वपि मता यत्र रसाद्यनुगमः स्फुटः। अस्य पाठस्य पाठ्यांशतत्त्वम् अन्तिमं वर्तते काव्यशास्त्रस्य प्रस्थानानि। काव्यशास्त्रे प्रस्थानशब्दे सम्प्रदायशब्दस्यापि प्रयोगः भवति। भवन्तः जानन्ति यत् अस्माकं सर्वेषां शरीरं वर्तते। शरीरे सारभूतः पदार्थः कः वर्तते, यः आत्मशब्देन कथ्यते,
तस्य आत्मभूतस्य पदार्थस्य अन्वेषणाय अनेकानि दर्शनानि प्रवृत्तानि जातानि। तथैव काव्यशास्त्रे काव्ये तु अनेकानि तत्त्वानि भवन्ति, शब्दः भवति, अर्थः भवति, एवं दोषाः भवति, अलङ्काराः भवन्ति, गुणाः भवन्ति, रसः भवति। एतेषु सर्वेषु काव्यतत्त्वेषु प्रधानं तत्त्वं किं वर्तते? एतदन्वेषणाय काव्यशास्त्रं प्रवृत्तम्। अतः आत्मतत्त्व निरूपणस्य विषये मतभेदम् आश्रित्य अत्र काव्यशास्त्रे षट् प्रस्थानानि प्रवृत्तानि सन्ति। तत्र प्रथमं वर्तते रसप्रस्थानम्। इदं प्रस्थानं रसमेव काव्यात्मानं स्वीकरोति। भरतेन उक्तमेव पूर्वं, न हि रसादृते कश्चन अर्थः प्रवर्तते। रसः एव काव्यस्य आत्मा वर्तते। रसः एव काव्यस्य आत्मा अस्मिन् प्रस्थाने प्रतिपाद्यते। अग्निपुराणेऽपि विष्णुपुराणेऽपि एवं प्रतिपादितं वर्तते। वाग्वैदग्ध्यप्रधानेऽपि रस एवात्र जीवितम्। अपरं वर्तते अलङ्कारप्रस्थानं, भामहादिभिः प्रवर्तितं। भामहादिभिः विचारितं यत् रसस्य प्राधान्यं भरतेन यदुक्तं तत् नाट्यदृशा वर्तते, किन्तु श्रव्यकाव्यं भवति, काव्यं शब्दार्थरूपं भवति, तत् शब्दार्थयोः प्राणत्वेन स्वीकृतं वर्तते अलङ्कारः। अलङ्कारं विना शब्दार्थयोः काव्यत्व व्यवहारः न सम्भवति। अतः अलङ्कारमेव काव्यात्मानं मन्यते। रीतिप्रस्थानं यत् वर्तते, एतद् रीतिप्रस्थानं रीतिमेव काव्यात्मानं स्वीकरोति। रेखासु यथा चित्रं सन्निहितं भवति तथैव रीतिषु एव काव्यं भवति। रेखासु यथा चित्रं समाविष्टं भवति, रेखाः विना काव्य चित्रस्य अस्तित्वं पृथक् न भवति, तथा रीतिषु काव्यं भवति। रीतिं विना काव्यस्य अस्तित्वं नास्ति इति रीतिरात्मात्र काव्यस्य। ध्वनिप्रस्थानं काव्यस्य आत्मा ध्वनि, ध्वनि इति व्यङ्ग्यार्थः काव्यात्मत्वेन स्वीकृतः। तत्रापि इदानीमेव मया प्रतिपादितं यत् रसः वर्तते मुख्यः। अपरं वर्तते वक्रोक्तिप्रस्थानं। स कुन्तकः कथयति यत् वक्रोक्तिः काव्यजीवितं, काव्यस्य जीवितं। वक्रावुक्तिः प्रसिद्धप्रस्थानातिरेकिनी, अर्थात् प्रसिद्धप्रस्थानातिरेकिनी विचित्रा यभिधाया वर्तते, सा वर्तते वक्रोक्तिः। औचित्यप्रस्थानं रसः अपि रसः तदैव भवति यदा रसे औचित्यं परिपाल्यते। यथा हास्यरसस्य विभावः यदि कश्चन गुरुः क्रियते तदा तत्र हास्यरसः रसत्वं न एति रसाभासत्वं प्राप्नोति। एवं वीररसस्य विभावः यदि कश्चन गुरुः युधिष्ठिरादिः विधीयते अर्जुनस्य, तर्हि तत्रापि वीररसाभावः भवति। एवं औचित्यं सर्वथा पालनीयं, तर्हि औचित्यमेव काव्यस्य जीवितम्। एवं प्रस्थानानि एतानि षट् प्रसिद्धानि सन्ति। एतेषां प्रस्थानानाम् उल्लेखः अलङ्कार सर्वस्वे प्रारम्भे विराजते। अद्य मया एवं रीतेः उद्गमः विचारितः। तत्र विचारितं यत् रीतेः उद्गमस्थलं किं वर्तते। वेदे रीतिशब्दस्य प्रयोगः कस्मिन् कस्मिन् अर्थे जातः, रीतेः लक्षणं किं विराजते, रीतेः सम्बन्धः केन वर्तते, रीतिशब्दार्थे के शब्दाः प्रभृतयः शब्दाः प्रयुज्यन्ते, एतत् सर्वम् अत्र मया विचारितं। तदनन्तरं रीतेः विकासः कथं जातः इति विचारितं। तदनन्तरं दोषस्य उद्भवः, उद्गमः, उद्गमस्थलं वेदः वर्तते, व्याकरणं वर्तते इत्यपि विचारितं। दोषाः ये भवन्ति काव्ये हेयाः भवन्ति, त्याज्याः भवन्ति। अतः दोषाणां निरूपणं काव्ये विधीयते। दोषास्तु नैके प्रतिपादिता। तो दोषस्य सर्वस्य दोषस्य मूलं वर्तते वस्तुतः अनौचित्यम्। अनौचित्यस्य त्यागे सति काव्ये दोषः न आगच्छति। दोषयुक्तं काव्यं वस्तुतः अकीर्तये भवति। एवं दोषाः हेयरूपेण काव्यशास्त्रे प्रतिपाद्यन्ते इत्यपि यत्र प्रतिपादितं। दोषाः मुख्यरूपेण पञ्च स्वीकर्तुं शक्यन्ते। पदगतः दोषः,
पदांशगतः दोषः, वाक्यगतः, अर्थगतः, रसगतश्चेति एतत् सर्वमत्र विचारितम् एवं अद्यतनः यः पाठः स पूर्णताम् एति।